विधाम देवगणा पितरश्चोपासते दया माम अद्य मेधयाग्ने मेधाविनम कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यं जगन्नाथाय ते नमः। ज्ञानतिमिरांधस्य ज्ञानांजन शलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। परम सम्माननीयः व्यासस्त्री परिवारस्य महामान्याः सदस्याः, ये सदस्याः संस्कृत मातुः सेवायै बद्धादराः, कलस्पर्शि विद्वांसः संस्कृत साहित्यस्य समाज सेवा क्षेत्रे अपि विशिष्टां भूमिकां निर्वहन्ति मे। यतो हि समाजस्य रक्षायै येषां शास्त्राणाम् आवश्यकता वर्तते येषां शास्त्राणां प्रसारे प्रचारे च इमे आचार्याः, गवेषकाः, छात्राः, शिष्याः सर्वे तु बद्धादराः सन्ति। हितशास्त्रजलाः इमे आचार्याः संस्कृतस्य विकासाय यथा उद्यमं कुर्वन्ति अस्माभिः सम्मिलिताः सन्त प्रायश वर्ष द्वयात् प्रागेव करुणाकालात् अद्यावधि अस्माभिः सम्मिलिताः सन्तः साक्षात् परम्परया च संस्कृतशास्त्राणां पर्यालोचने सहायकाः भवन्ति। अतः व्यासस्य परिवारपक्षतः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः अहं सर्वेभ्यः साधुवादं ज्ञापयामि। मन्याः जानन्ति इयमेव अस्माकं यात्रा न तु सामान्य यात्रा भवति, इयमेव ऐतिहासिक यात्रा। अस्यां यात्रायां केवलं ज्ञानस्य चर्चा भवति। तत्र ये वयस्काः सन्ति, ये तु शास्त्रिणः सन्ति, तेषां कृते पुनः शास्त्राणामेव परिष्करणं भवति। अतः तेषां कृते इयं तु प्रत्यभिज्ञा भवति। ये तावत् नवीनाः समागच्छन्ति तेषां कृते वृत्तिदायिका भवति। कथमिति चेत् ये तु प्रश्नाः सन्ति, ये तु समस्याः सन्ति, यत्र यत्र सन्देहः वर्तते प्रायशः अत्र अप्रश्ने कृतेपि समाधानं भवति। विद्वांसः सर्वे सिद्धाः सन्ति। अतः इयमेव यात्रा एका ऐतिहासिकी यात्रा। भविष्यत्काले भविष्यति न वा न जाने, कालोऽयं निरवधि विपुला च पृथ्वी। किन्तु प्राचीनकाले एतादृशी यात्रा न केनापि आयोजिता। व्यासश्री परिवारस्य गर्वस्य अयं विषयः। तत्र विदुषाम् आशीर्वादः, शारदाम्बिकायाः आशीर्वादः, सर्वेषु राज्येषु ये दत्तप्राणाः संस्कृतज्ञाः सन्ति तेषां श्रद्धा भक्तिश्च। मन्याः अद्य अस्माकं यात्रायाः किञ्चित् पटपरिवर्तनं क्रियते। पाण्डुलिपि ग्रन्थानां महान् समवायः भारतवर्षे वर्तते। तत्र पाण्डुलिपिग्रन्थानामुपरि गवेषणं भवति। अद्य अस्माभिः सह ये विद्वांसः सम्मिलिताः सन्ति स्वकीयं अनुभवम् उपस्थापयितुम्। अहं तावत् भाग्यवान् अस्मि यत् इमे आचार्याः कदाचित् अत्रैव कोलकातानगरे मम प्रथमछात्राः आसन्। ते तु बहु सङ्कल्पं कृत्वा, बहु प्रयासं कृत्वा इतः प्रारभ्य, कोलकातातः प्रारभ्य तिरुपतिं यावत्, तिरुपतितः प्रारभ्य पुनश्च मद्रास्, मद्रपुरीतः पुनश्च दिल्लीं प्रति, दिल्लीतः पुनश्च कोलकातानगरं प्रति आगत्य इमे तु इदानीं मातङ्गिनी हाद्रा सर्वकारीयमहाविद्यालये अध्यापकत्वेन कार्यं कुर्वन्ति। अहं तु गर्वितः अस्मि। मम मनसि महान् आनन्दः, यतोहि अस्माभिः रोपितः बीजः अद्य तु अङ्कुरोद्गमः जातः। ततः पुष्पाणि, पत्राणि च जातानि, फलमपि इदानीम् अस्माभिः दृश्यते। अद्यत्रैव महाभागाः अद्य अस्माकं तु आधारपुरुषाः, ते किरातार्जुनीयस्य पाण्डुग्रन्थस्य उपरि एव कार्यं कृतवन्तः। तत्र पिहेच्डि अपि तेषाम्। तत् अतिरिच्य बहूनां पाण्डुग्रन्थानां
अध्ययनम् एभिः कृतम्। अतः अस्माकं सौभाग्यम् अद्य देवव्रत बेरा महोदयः एव अस्माकं आधारपुरुषः अस्माभिः संयुक्ताः सन्तः। एतावत् किरातार्जुनीयस्य प्राप्त पाण्डुलिपिग्रन्थानां गवेषणम्। गवेषणायाः धारा का इति कृते तत्र तु धारात्रयं सर्वत्रैव प्रतिभाति। प्रथमा धारा भवति इतः पूर्वं किं कृतम्। द्वितीया धारा भवति भवन्तः किं कर्तुम् इच्छन्ति। तृतीया धारा भवति भवद्भिः यत् कृतं तदनन्तरं किम् अवशिष्यते यत् परवर्तिनि काले तु गवेषकाः करिष्यन्ति। तेन समाजस्य कः लाभः स्यात्। अनेनैव त्रिपथगा गवेषणाधारा भवति। अतः इमे आचार्याः पाण्डुलिपिग्रन्थानां सम्यक्तया एव परिदर्शनं कृतं। तदनन्तरं पाण्डुलिपिग्रन्थानाम् उपरि गवेषणं कृतं। विद्यावारिधि उपाधि अपि प्राप्तवान्। पुनश्च ते कथयिष्यन्ति तत्र के अध्यायाः तैः परित्यक्ताः येषाम् उपरि गवेषणम् अपि। अस्तु, अद्य कार्यक्रमस्य संयोजनार्थम् अस्माकं कनिष्ठभ्राता प्रशान्तकुमार महला महोदयः, कनिष्ठभ्रातरः इमे अत्र जनाः निमिताः शास्त्रस्य तलस्पर्शिनः विद्वांसः, शाब्दिकाः अर्थशास्त्रपारङ्गताः भवन्ति रायगंज विश्वविद्यालयस्य संयोजकत्वेन कार्यं कुर्वन्ति अस्माभिः। पश्यन्तु, यदा सत्कर्म क्रियते तदा तु बहुषु स्थलेषु अंशवः आगत्य एकी भवन्ति। तदेव व्यासस्य परिवारस्य अस्य विजययात्रा भवति। द्वितीयपर्याये अस्माभिः दुर्गासनदत्त महोदय कथं दत्तहृदयः, चिन्तयन्तु, तिरुपत्यां भवन्तु अथवा उत्कले भवन्तु अथवा दिल्लीनगरे, इदानीं दिल्लीनगरे ते सन्ति। एतादृशाः युवानः अपेक्ष्यन्ते संस्कृतस्य रक्षार्थं। दिल्लीनगरात् एव वयं सृष्यामः वैदिकीं मन्दाकिनीं। विश्वनाथ महतो महोदयः इदानीं सौभाग्यात् कुत्रापि वृत्तिर्भविष्यति। प्रशान्तमहलामहोदयानां सख्यात् आशीर्वादः वर्तते तेषाम् उपरि, तत्रैव ते विद्यावारिधिं कुर्वन्ति। किन्तु विद्यावारिधि काले एव तेषां वृत्तिर्भविष्यति। इतोपि आनन्दस्य विषयः न भवति नैवन्द्या सरस्वती अस्माकं संस्कृतसाहित्यस्य संस्कृतमातुः, अयमेव आशीर्वादः। अपि च अस्माभिः सह सन्ति उमाकान्तपण्डा महोदय, अस्माकं जे निर्देशकः, इतिहासविभागस्य वरिष्ठाः अध्यापकाः अपि संस्कृतं प्रति स्वकीयां श्रद्धां प्रदर्श्य सदा सर्वदा आगच्छन्ति। किं वदिष्यामि, प्रीति पुजारा भगिनी वर्तते गुजराततः, नारायण महोदया केरलतः अत्र सन्ति, गतिकृष्ण झारखण्डतः वर्तते, अन्येपि बहवः विद्वांसः, अरुणिमा शर्मा महोदया असमतः सन्ति। अत एव मिनी भारत इति अस्माभिः कथयितुं शक्यते। आगच्छन्तु, अस्माकम् आचार्या हरेकृष्ण सत्पथी महोदया झटिति एव प्रविशन्ति, ततः पूर्वं तावत् कार्यक्रमं परिचालयामः। अहम् अनुरुन्धे, दुर्गासनरथ महोदयं वैदिकमङ्गलवाक्यम् उपस्थापयन्तु। तदनन्तरम् अस्माकं प्रशान्तकुमार महोदया महोदयानां मुखारविन्दात् निःसृता वाणी एव कार्यक्रमं परिचालयिष्यति। जयतु भारतं, जयतु संस्कृतम्। श्रीमद्भ्यो गुरुभ्यो नमः। हरिः ॐ। या ते धामानि परमाणि यावमा या मध्यमा विश्वकर्मन्नुतेमा शिक्षा सखिभ्यो हविषस्वधावस्वयं यजस्व तन्वं वृधानः वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अत्याहूवेम स नो विश्वानि हवनानि जोषद विश्वसं भूरवसे साधु कर्म विश्वकर्मन्हविषा वावृधानस वयं योजसव पृथिवीमुतद्याम् मह्यं त्वन्ये अभितः सपत्नाः इहास्माकं मघवा सूरिरस्तु यो नः पिता जनिता यो विधाता धामा निवेद भुवनानि विश्वा यो देवानान्नामधा एक एव तग्सं प्रश्नं भुवनायं त्वन्या हरिः ओ ॐ
अचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। अयमान्याः महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः सभापतयः अस्माकं समेषां गुरवः प्रातस्मरणीयः वाग्मिनः बहुनाम विश्वविद्यालयानां कुलपतिचरः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः भारतमातुः योग्यपुत्रेषु अन्यतमाः आचार्यः हरेकृष्ण सत्पथी महोदयः। यद्यपि ते इदानीं कार्यव्यस्ताः सन्ति झटित्येव आगमिष्यन्ति। तेषां महोदयानाम् अद्य अत्र आदौ कार्यक्रमस्य प्रारम्भे अहं साधुवादं कृतज्ञतां धन्यवादं च व्याहरामि। येषाम् अनुकम्पया अयं कार्यक्रमः प्रचलति इति हेतोः व्यासश्रीपरिवारपक्षतः तेषाम् उमाकान्तपण्डामहोदयः सर्वे अत्र उपस्थिताः सन्ति। कार्यक्रमस्य प्रारम्भे तेषां समेषाम् आदौ अहं स्वागतं करोमि। अस्माकं कार्यक्रमस्य ये भवन्ति सभापतयः आचार्यः हरिकृष्णसत्पथीमहोदयः ते इदानीं तु संयुक्ताः सन्ति अस्माभिः सह इति हेतो महोदयान् अनुरुन्धे अस्य कार्यक्रमस्य किम् उद्देश्यं कार्यक्रमस्य रहस्यम् अस्मिन् विषये ते किञ्चित् अत्र उपस्थापयिष्यन्ति पुनश्च आशीर्वचोभिः अस्मान् सनाथयिष्यन्ति आचार्यः। धन्यवादाः प्रशान्तमहलामहोदयाः। अहम् अतीव आनन्दितः यत् पल्लीतः आरभ्य दिल्लीं यावत् बहवः एव विद्वांसः बहवः विदुष्यः अत्र व्यासश्रीपक्षतः आयोज्यमाने अस्मिन् सत्रे योगदानं कुर्वन्ति। अत्र कारणं भवति व्यासश्रीपरिवारेण सार्धं ये संयुक्ताः भवन्ति ते निश्चितरूपेण अतितराम् उपकृताः भवन्ति लाभान्विताः भवन्ति एंड बहुविधतया एव लाभान्विताः भवन्ति। अत्र अध्ययनप्रसङ्गे अध्यापनप्रसङ्गे अनुसन्धानप्रसङ्गे शास्त्राणां प्रासङ्गिकताप्रसङ्गे शास्त्राणां साम्प्रतिकसमाजे आवश्यकताप्रसङ्गे बहुविधविषये आलोचनं भवति। बहुविधाः जनाः विद्वांसः अत्र योगदानं कुर्वन्ति। अत्र अनुसन्धातारः उपकृताः भवन्ति विद्यार्थिनः उपकृताः भवन्ति तरुणाः अध्यापकाः अपि उपकृताः भवन्ति प्रवीणाः अपि लाभान्विताः भवन्ति। भवतु सर्वेभ्यः पुनरेकवारं नमो नमः अभिनन्दनम् अभिवादनं व्यासश्रीपरिवारपक्षतः क्रियते। अद्य महान् आनन्दस्य विषयः यत् अस्माकं ये आधारपुरुषरूपेण योगदानं कुर्वन्ति ते तरुणाः अध्यापकाः अस्माकं सर्वेषाम् आशीर्वादाः अस्माकं साधुवादस्य ते भाजनानि भवन्ति। ते भवन्ति देवव्रतमहोदयाः येषां विषये सम्प्रति महलामहोदयैः सूचना प्रदत्ता किरातार्जुनीयम् आधारीकृत्य विशेषतः किरातार्जुनीयम् आधारीकृत्य या या पाण्डुलिपयः विभिन्नेषु स्थानेषु उपलभ्यन्ते ताः पाण्डुलिपिः आधारीकृत्य ते स्वकीयं भाषणमद्य प्रदास्यन्ति। भवन्तः सर्वे जानन्ति भारतवर्षस्य यदि काचन सम्पत्तिः अस्ति तर्हि सा सम्पत्तिः भवति अस्माकं मेनुस्क्रिप्ट् सम्पत्तिः। एतावता कालेनापि महान् परिश्रमः अस्माभिः कृतः भारतसर्वकारैः कृतः अस्माकं राज्यसर्वकारैः अपि कृतः किन्तु सर्वासां पाण्डुलिपीनाम् अध्ययनं तु दूरे वर्तते किन्तु पाण्डुलिपीनां सङ्ग्रहः अपि एतावता कालेन न सञ्जातः। एकस्मिन् समये यदा मुरली मनोहर जोशी महोदयाः शिक्षामन्त्रिणः आसन् मानवसम्बलविकासमन्त्रिणः तस्मिन् समये NMM नेशनल् मेनुस्क्रिप्ट् मिशन् इति संस्थायाः संस्थापनं ते कृतवन्तः। तद्द्वारा बहूनां पाण्डुलिपीनां सङ्ग्रहणम् अस्माभिः कृतं किन्तु परवर्तिनी काले NMM प्रायशः किमपि कार्यं न कृतवान् येन प्रकारेण
जस्मात् हेतुः संप्रति पाण्डुलिपीनाम् अध्ययनम् अस्माभिः न कृतम्, विश्लेषणमपि न कृतम्, अनुसन्धानमपि न कृतम्। एतदर्थम् अहं वेरामहोदयेभ्यः धन्यवादं समर्पयामि यत् किरातार्जुनीयम् आधारीकृत्य, सर्वाणि काव्यानि आधारीकृत्य बहवः पाण्डुलिपयः, नैषधकाव्यस्य शताधिकाः पाण्डुलिपयः, कालिदासकाव्यानां शताधिकाः पाण्डुलिपयः। पाण्डुलिपीनां यदि अस्माभिः परामर्शः क्रियते तर्हि किं भवति, कः भवति यथार्थपाठः? कदाचित् कदाचित् समयानुक्रमेण अस्माकं यः यथार्थपाठः प्रकृतः पाठः सः कदाचित् विकृतः भवति, किन्तु पाण्डुलिपीनां यदि आश्रयः अस्माभिः क्रियते तर्हि बहूनां पाण्डुलिपीनां तुलनात्मकाध्ययनद्वारा अस्माभिः ज्ञातुं शक्यते यत् कः पाठः प्रासङ्गिकः समुचितः एव भवति। भवतु, किरातार्जुनीयम् आधारीकृत्य बहवः पाण्डुलिपयः यद्यपि विद्यन्ते तासां सङ्ग्रहः वेरामहोदयैः कृतः, ताः पाण्डुलिपिः आधारीकृत्य किरातार्जुनीयसदृशम् एकं महाकाव्यं, बहु गुरुत्वपूर्णं महाकाव्यं महाभारतम् आधारीकृत्य। तत् काव्यमेव चिरन्तनं भवति, तस्य काव्यस्य प्रासङ्गिकता सर्वत्र सर्वदा एव विद्यते। कालिदासस्य साहित्यं, माघस्य साहित्यं, भारवेः साहित्यं, नैषधकारस्य साहित्यं, श्रीहर्षस्य साहित्यं, बाणभट्टस्य साहित्यं सर्वदा युगोपयोगी एव विद्यते। कुत इति चेत् प्रायशः 2000 वर्षेभ्यः प्राक् विरचितानाम् एतेषां काव्यानाम् अद्यापि पाठनं भवति, पठनं भवति, अनुशीलनं भवति, विश्लेषणं भवति। किन्तु प्रादेशिकभाषायां विरचितानां साहित्यानां प्रायशः आयुः कियत् विद्यते, आयुः कालः तेषां जीवनावधिः काव्यानां प्रायशः अधिका शतं वर्षाणि यावत्, तदनन्तरं प्रायशः ते ग्रन्थाः विलुप्ताः भवन्ति। किन्तु कालिदासस्य मेघदूतं, वेदः, उपनिषत्, संस्कृतभाषायां ये ग्रन्थाः विरचिताः ते ग्रन्थाः अद्यापि अस्माकं कृते प्रासङ्गिकाः। कृतम् इति चेत् संस्कृतभाषा भारतवर्षस्य आत्मा, संस्कृतभाषा एव वाल्मीकेः भाषा, व्यासस्य भाषा, संस्कृतभाषा एव वसिष्ठस्य भाषा, संस्कृतभाषा अस्माकं पूर्वऋषीणामेव भाषा, पूर्वकवि क्रान्तदर्शिनां कविनामेव भाषा। अतः तस्यां भाषायां विरचिताः एते ग्रन्थाः, विरचितानि काव्यानि अद्यापि अस्माकं कृते प्रासङ्गिकानि भवन्ति। अतः भवन्तः सर्वे अद्य सर्वे सावधानैः सर्वैः श्रोतव्यं पाण्डुलिपीनां प्रसङ्गे। पाण्डुलिपयः कथं सङ्गृह्यन्ते, पाण्डुलिपिषु विभिन्नासु पाण्डुलिपिषु कथं पाठान्तराणि सन्ति, तथापि अस्माकं विवेक अनुसारेण तथा च प्रसङ्गानुसारेण उपयुक्त तत्र पाठस्य निर्धारणम् अस्माभिः क्रियते। भवन्तः सर्वे जानन्ति पाण्डुलिपि प्रसङ्गे उत्कलप्रदेशे बहूनि कार्याणि कृतानि केदारनाथमहापात्रमहोदयैः, बहूनां पाण्डुलिपीनां सङ्ग्रहः कृत्वा राज्यसङ्ग्रहालये एव संस्थापितः। तदनन्तरं नीलमणिमिश्रमहोदयः, भगवान् पण्डामहोदयः, सम्प्रत्यपि अस्माकं ज्येष्ठभ्रातृभिः श्रीरुद्धदासमहोदयैः सपत्निकैः बहूनि कार्याणि क्रियन्ते। अतः प्रथमतः पाण्डुलिपीनां विषये आफ्रेट् इति कश्चन अस्माकं वैदेशिकः विद्वान् केटलोगर् सब् केटलोगर् इति विषये भारतवर्षे उपलब्धानां पाण्डुलिपीनाम् एव सङ्ग्रहणं कृत्वा केटलाग् एव तैः डेस्क्रिप्टिव् केटलाग् अपि
वर्णितं भवतु किन्तु यद्यपि डेस्क्रिप्टिव कैटलॉग मध्ये पांडुलिपयः दृश्यन्ते तथापि अस्माभिः प्रत्यक्षेन क्रियन्ते इति दुःखस्य विषयः परितापस्य विषयः पांडुलिपयः विलुप्ताः भवन्ति क्रमशः अतः अस्माकम् अनुसंधानस्य जाधारा साधारा यदि पांडुलिपिम् आधारीकृत्य क्रियते तर्हि तत्र किमपि मौलिकता एव उपदिश्यते किमपि तत्र नूतनत्वमेव अवश्यम् आगमिष्यति अतः अनुसंधातॄणां प्रोत्साहनार्थम् एतादृशाः विषयाः अस्माभिः आलोच्यन्ते अत्र मम विश्वासः सर्वेषाम् अध्यापकानां संस्कृतज्ञानां पाण्डुलिपिं प्रति आग्रह सृष्टिः अवश्यं भविष्यति देवव्रत बेरा महोदयः तदर्थमेव समीचीनाः आधारपुरुषाः भवन्ति व्यासश्रीपरिवारपक्षतः तेभ्यः महोदयेभ्यः अहं वारं वारं शुभेच्छाः शुभकामनाः वितरामि अत्र ये वरिष्ठाः उपस्थिताः सन्ति ते कवयः विद्वांसः अध्यापकाः संस्कृतज्ञाः अनुसन्धातारः तेभ्यः सर्वेभ्यः नमो वाक्यं प्रसास्महे ये च कनिष्ठाः विद्यन्ते ये च छात्राः अनुसन्धातारः तेभ्यः सर्वेभ्यः मम शुभाकांक्षाः शुभाशीर्वादं विनिवेद्य विरमामि विस्तरात् धन्यवादः नमस्कारः धन्यवादाः आचार्याः भवन्तः स्वल्प समयेन तत्र पाण्डुलिपीनां का आवश्यकता तत्र नेशनल मेनुस्क्रिप्ट मिशन अस्मिन् विषये पुनश्च यथार्थ पाठसंग्रहार्थं कथं पाण्डुलिपीनां प्रयोजनम् अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः पुनश्च डेस्क्रिप्टिव केटलॉग पुनश्च एनसीसी न्यू केटलॉगस केटलॉगरम इत्यादि विषये भवन्तः सम्यक् अत्र उपस्थापितवन्तः यथा अस्माकम् आचार्याः कथितवन्तः यथार्थ पाठः कः अस्मिन् विषये यदि कोऽपि ज्ञातुम् इच्छति तर्हि पाण्डुलिपीनाम् अध्ययनं तर्हि तस्य अवश्यमेव कर्तव्यं यथा अस्माकं ये अत्र छात्राः संयोजिताः सन्ति गवेषकाः सन्ति यदा ते मेघदूतं पठन्ति कस्मिन् कुत्रचित् आषाढस्य प्रथमदिवसे लिखितमस्ति कुत्रचित् आषाढस्य प्रथमदिवसे इत्यपि लिखितमस्ति तर्हि थकार षकारयोः सामान्यमात्रम् एका रेखा तत्र भ्रान्तिं जनयति इति हेतु कः पाठः शुद्धपाठः यदि कोऽपि ज्ञातुमिच्छति तर्हि पाण्डुलिपिः एकमात्रं तस्य शरणम् एतादृशं विषयम् अद्य अस्माकम् आलोच्य विषयः अस्माकं महत् सौभाग्यं पाण्डुलिपि विषये तत्र गवेषणां कृतवन्तः देवव्रत बेरा महोदयाः अत्र उपस्थिताः सन्ति ते किरातार्जुनीयं महाकाव्यानाम् उपरि उपलब्धानां पाण्डुलिपीनां तत्र विविच्य कथं शुद्धपाठस्य आविष्करणं भवति वा कः शुद्धपाठः कः अशुद्धपाठः अस्मिन् विषये ते आलोचनं करिष्यन्ति इति हेतोः तेषां महोदयानाम् अत्र इदानीम् अहं स्वागतं करोमि ते कृपया तेषां विषयम् उपस्थापयन्तु इति श्रूयते महोदय श्रूयते महोदय श्रूयते श्रूयते मूकं करोति वाचालं पङ्गुलङ्गयति गुरुं यत्कृपातं हं वन्दे परमानन्दमात्मं गुरु ब्रह्म गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरुदेव नमः महर्षि वैशदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रं पक्षतः परिचालितस्य शतकाव्य व्याख्यानमाला कार्यक्रमस्य परम सम्माननीयः सभापतयः भारतवर्षस्य विद्वत्प्रवराः भारतमातु योग्यतमपुत्राः विभिन्नेषु विश्वविद्यालयेषु कुलपतिचराः श्रीमन्त आचार्य हरकृष्ण सरस्वती महावागेभ्य मम प्रणमाञ्जलि निवेदयामि अस्य कार्यक्रमस्य ये मूलभूता समन्वयका प्रसिद्धा आशुकवयः आलङ्कारिकाः आचार्य श्रीमंत बुद्धेश सारंगी महावागेभ्य तेभ्य सादर पूर्वकं कृतज्ञतां प्रणमाञ्जलि निवेदयामि अस्य कार्यक्रमस्य संचालने दक्षाः वस्तुतः एते शाब्दिकाः आचार्य श्रीमंत प्रशांत मोहला महोदयाः तेभ्य आचार्येभ्य कृतज्ञतां प्रणमाञ्जलि निवेदयामि अन्तिमे तावत् गणमाध्यमेन उपस्थिताः वरिष्ठ आचार्याः प्राध्यापकाः
14 छात्राः वस्तुतः संस्कृत अनुरागिनः सन्ति अस्मिन् शुभावसरे सर्वेभ्य नमस्कारं वितीर्य मत्कृते प्रदत्त विषयाः किरातार्जुन महाकाव्यस्य प्राप्त पाण्डुलिपीनां गवेषणं शीर्षकम् उरलिखित मम व्याख्यानं भवतां पुरस्तात् उपस्थापयामि। आदौ तु मातृका शास्त्रं किम्? अहं तु विषयभेदेन उच्यते। मातृका शास्त्रं किम्? मातृका शास्त्रं किम्? आङ्ग्लभाषाया यत् मेनुस्क्रिप्ट् वा पाण्डुलिपि इति उच्यते। पाण्डुलिपि इत्युक्ते अमुद्रित पुस्तकं विद्याचर्चाया प्रयुक्तं भवति। हस्तलिखित पाण्डुलिपि शिक्षणे पुस्तकस्य भूमिका निर्वहन्ति स्म। पुस्तकानां आदान प्रदान कृत्वा पाण्डुलिपि द्वारा एकस्मात् स्थानात् अन्यस्मिन् स्थाने वितरितम्। विद्यायाः आदान प्रदानस्य माध्यमरूपेण हस्तलिखित पाण्डुलिपीनाम् उपयोग भवति स्म। स्मर्तव्यं यत् पाण्डुलिपेः पुस्तकत्वात् पाण्डुलिपि विद्यापि पुस्तकालय विज्ञानस्य शाखारूपे मन्यते। इति तु मातृका शास्त्रं किम् इति उक्तम्। आदौ तु मातृका शास्त्र एवं च लिपि विज्ञानम् आवयोः सम्बन्ध कथं वर्तते? न मातृका शास्त्र लिपि विज्ञानं च सम्बन्ध अतीव समीपस्थ आसीत्। प्राचीन भारते बहवः लिप्या प्रयुक्ता सन्ति। प्रत्येकस्मिन् प्रदेशे एका लिपि प्रचलिता प्रचलति स्म। यदि प्रान्तभेदे पश्यामः तर्हि दक्षिणभारते अधिकाधिकं ग्रन्थलिप्या मातृका प्राप्यन्ते। यदि वा काश्मीरप्रान्ते पश्यामः तर्हि शारदालिपि मातृका प्राप्यन्ते। अथवा प्रान्तभेदे देवनागरी नन्दिनागरी नेवारी ओडियालिपि मध्ययुगीय बङ्गीयलिपि विभिन्ना लिपि प्राप्यन्ते। तदर्थं लिपिज्ञानम् आवश्यकम् अस्ति। आदौ तु लिपिज्ञानम् एवं मातृकाशास्त्र आदौ मध्ये सम्बन्ध ज्ञातव्यम्। तर्हि सम्पादनकार्ये सरलता भविष्यति एव। तर्हि मातृका कथं सङ्ग्रहः करणीयम् इति मातृका सम्पादनसरणे विषये किञ्चित् कथयामि। सौधप्रबन्धनिर्माणकार्ये मातृकासरणे प्रधानस्थानं प्राप्यते। मातृकासम्पादने तीक्ष्णबुद्धि आवश्यकता अस्ति, व्याकरणज्ञानमस्ति आवश्यकता अस्ति, क्रियाज्ञानं शब्दकोशज्ञानं बाह्यज्ञानं विशेषतः लिपिज्ञानस्य आवश्यकम्। ग्रन्थसम्पादनं तु अतीव दुष्करं कार्यं। वस्तुतः उपलब्धमातृकासु मातृकायाः अस्य पाठः आदर्शतया परिगणः इत्थं व्याख्यानस्य सम्पादनकर्मणि मातृकेय महत्प्राधान्यं भजते। भारतवर्षेऽस्मिन् प्राचीनमनीषिप्रवराणां चिन्तनस्रोत स्रोत शब्दसन्ततीनां संरक्षणं चिरात् मातृकासु समाजयत्। वस्तुतः भारतीयसंस्कृतिपरिचय सर्वासु अपि शाखासु आत्मानं प्रकर्षणम् आविष्कुर्वन्तः ते ग्रन्थाः। मातृकरूपेण अपरिमाणाः मातृकाग्रन्थागारेषु समुपलभ्यन्ते। अत एव सुविस्तृत ग्रन्थसमुदायान् सम्पाद्य तेषां प्रकाशनम् अवश्यं करणीयम्। तत् कथं करणीयम् इति चेत् उच्यते, आदौ तु प्राचीनभारते ग्रन्थसम्पादनप्रक्रिया विषये पश्यामः। प्राचीनभारते कथं ग्रन्थसम्पादनं भविष्यति तेषां विषये किञ्चित् आलोचयामः। हस्तलिखितानि मातृकपुस्तकान्यसृत्य प्राचीनकृतीनां मूलग्रन्थ आविष्करणं यत् आङ्ग्लभाषायां क्रिटिकल् एडिशन् वा क्रिटिकल् टेक्स्ट् एडिटिङ्ग् इति उच्यते। मूल ग्रंथ इति ग्रंथ कृता यत् रूप विरचिता तद् रूप तस्य कृति। बहुवर्षेभ्य पूर्वं विरचितानां श्रुति परंपराया लेखन परंपराया च प्राप्त ग्रंथानां प्रतिलिपिषु पाठभेदा प्रक्षेपादस्य सर्वथा सुलभा एव नासीत्। एष संस्कृत ग्रंथानां विषये
विशेषेण संभवति इत्यपि वक्तुं शक्यते किंबा तत्र बहुनि कारणानि सन्ति यथा गीर्वाणी दाने बहुकालात् आरभ्य सर्वत्र प्रचारः अस्ति परं भारतदेशे प्रान्ते प्रान्ते लिपयः भिन्न वर्तते यथा लिपिनाम् उपयोगोऽपि भिन्न भिन्न स्थाने भिन्न रूपम् आधारीकृत्य लेखनमासीत् कदाचित् भोजपत्र रूपेण भोजपत्र उपरि तालपत्र उपरि काष्ठफलकम् उपरि चर्मपटकम् उपरि कार्पासपटान् इत्यादीना उपरि लेखनम् आसीत् लेखनापि भिन्न यथा दारुमय वेणुमय तुलकादयः वर्तन्ते लेखन द्रव्याणि किम् आसीत् तद् भिन्नानि मसी अलक्तं गौरिकादीनि अन्त्यस्य प्रान्ते प्रान्ते लेखन संपादयः लेखन चिह्नानि च भिन्नानि दृश्यते लेखका अपि सर्वदा अभिज्ञा नासत् सर्वे जे लेखका आसन् ते तु सर्वदा अभिज्ञा नासत् इतः परम् एकस्य लिप्यां लिखितव्य मातृकव्य अपरस्य लिप्यां प्रतिकरणं तदा तदा इष्टम् आसीत् लेखकानां प्राय लिप्यान्तरे अज्ञान एकेन पठिता अन्येन श्रुते एव प्रतिलेखनम् अभवत् अस्याम् अवस्थायां लेखक प्रमादाः सुलभ एव प्राप्तुं शक्यते एवं न पूर्वमासीत् प्रत्यक्षरं लेखन प्रयासेनैव ग्रन्थानां प्रतिलिपिकरणम् अभवत् एवं प्रतिलिपिकरणकाले कथा एतादृश महोदयेन महोदयेन यत् उक्तं ये पाठभेदः कथम् आयाति तद्विषये यदि कथयाम यदा प्रतिलिपिकरणं भवति प्रतिलिपिकरणे किं भवति न लेखकानाम् अनवधनतया वर्णशब्दादीनां त्रुटि व्यत्यास एव सञ्जायते एवं च मातृकायां लिखिताक्षराणां दुर्गमतया दूरवधस्थलेषु पूर्वलेखनी लेखकस्य प्रमादस्थलेषु वर्णानां स्थलेषु च प्रतिलिपिकरण लेखकैः पाठकस्य यथा ज्ञानं दोषनिवारं क्रियते स्म एतादृश प्राचीन भारते संपादन प्रक्रियां देश दोष निष्कासनं भवति वर्तमान अधुना अधुना तु काले किञ्चित् असंपादन प्रक्रिया परिवर्तनं जायते कथं न अद्य उपलब्धासु मातृकासु मूल ग्रंथ किञ्चित् अन्य किञ्चित् यथा करणं दृश्यते एवं स्थिते संपादकेन कस्यचित् ग्रंथस्य विभिन्नेभ्य प्रान्तेभ्य विभिन्नासु लिपिषु लिखितान् सर्वान् हस्तलेखान् एकत्रीकृत प्रतिपदं पाठभेदान् अधिक अधिक पाठान् मूल पाठान् पाठ व्युत्पत्ति क्रमान् त्रुटिश्च प्रमाण प्रमाणि निष्ठाभि शोध प्रणालिभि संसध्य ऐतिहासिक दृष्ट्वा अन्यस्य विषयान् समालोच्य निरक्षीकरण अन्यान्य पाठेन मूल ग्रंथ निर्धारणे क्रियते सा अद्यतनीय मूल ग्रंथ संपादन पद्धति भवति यथा मूल ग्रंथ संपादने आधारभूतानि भवन्ति हस्तलिखितानि पत्राणि तानि च लेखकै एव लिखितानि तद्दृष्ट्वा दोषः लेखक मनोगत्यानुसारं भवति तस्मात् लेखकस्य मनोवीतं भवितुं संपादकः हस्तलेखेषु दृश्यमानानाम् अपपाठानां च कतिपयानि कारणानि दर्शयन्ति स्पष्टं महाभारते तात्पर्यटीकाय अस्माभिः यत् दृश्यते तत् अहं श्लोकं श्रावयामि कचित् ग्रन्थानां प्रक्षिपन्ति कचित् कचित् अन्तरितानि अपि कुर्युः कचित् व्यत्यासं प्रमादात् कश्चित् अन्यथा अनुत्सृतान्य अपि ग्रन्था व्यकुला इति सर्वथा उत्पन्न प्रायश सर्वे वर्तते इति यथा अर्थात् किमुच्यते न लेखक तत्र वाक्यानि पदानि प्रक्षिपन्ति कदाचित् कचित् वा निर्जास्यन्ति च विपर्ज्या सत्रिश्च कचित् प्रमादा जायते
कचित् समेधया इत्येव आदिक्रियते एवं मूलपाठेषु व्यकुलत्यं भवति मूलपाठेषु व्यकुलत्यं भवति एव पूर्वं उक्तं यत् दीर्घ प्रतिभाति यत् प्राचीन भारते कापि ग्रंथ संपादन प्रणाली प्रभुरा प्रवर्तते इति मातृका ग्रंथेषु सत्सु अपि भारतीय व्याख्यातारः शुद्ध पाठमेव स्वीकृत्य अन्यत् सर्वं तुस्मिन् निराकरिष्यति स्म इति प्रायश दृश्यते जे च पाठ आधुनिक ग्रंथ प्रक्रियानुसारं मुद्रित पृष्ठस्य अधोभागे प्रदर्श्य तथैव व्याख्यानेषु तत्र तत्र अपपाठ पाठांतर च प्राचां पश्चात्यां दक्षिणात्यां इत्यादि शब्दैः पाठांतराणि प्रदर्शन्ते प्राक्तन व्याख्यातारः केचन विशिष्य अलंकारिकाः भाष्यकाराश्च न केवलं हस्तलेखेषु दृष्टानां पाठानां व्याख्यानं प्रक्रियुः परन्तु मूलग्रन्थकाराणां बुद्धि प्रदिश्य एतेषां ग्रन्थकाराणां पाठः एवमेव स्यात् नान्यथ इति युक्तियुक्तं विविच्य उक्त सङ्गतपाठं सङ्गम्यन्ते स्म इत्युच्यते किमुच्यते न यदि पाठान्तर त्रय वा चत्वार पाण्डुलिपे नीत्वा संशोधनं कुर्मः तर्हि पाठदशा बहवः दृश्यन्ते एव तर्हि पाठदोषणं कारणं किम् पाठदोषणं कारणं किम् न लौकिकवाङ्मये लौकिकवाङ्मये पुराण इतिहासेषु च लिपिकारकारणेन व्याख्यातीनां मनोवृत्त्या वा भेदं प्राप्य मातृकाकोशेषु पाठान्तराणि सम्प्राप्तानि हस्तप्रतिपरम्परागत पाठस्य संशोधने प्रथमकार्यं भवति किं न प्रमाणभूत साक्ष्यप्रदर्शनं तथा समुचित पाठपरीक्षणं च ग्रन्थाकार लिखितैः शब्दैः युक्तान् ज्ञानाधिकान् च पाठभागा परिशील्य परिष्करणं विधेयम् कदाचित् एतादृश पाठभाग अपपाठ इत्यादि ध्येयन्ते हस्तप्रति परम्परागत पाठेषु बहवः दोषा आपतितानि एते च चक्षुष मानसिक आकस्मिक विवक्षिता वा भवन्ति अनुभवस्य आधारेण प्रतिलिपि करणावसरे दोषा दूरीकरणीया मातृका संशोधने मातृकाया काल तस्य वाङ्मय प्रकारः तथा तत् रचित प्रदेशानां च आधारेण लेखन दोषानां सूचीनिर्देशः यथा मया उच्यते काचित् बङ्गभाषायामपि त्रुटि वर्तते एतादृश मातृका यदा मातृका लेखकः कस्मिन् प्रान्ते आसीत् तेषां दोषोऽपि तादृश भवन्ति सर्वे जानन्ति एव किरातार्जुने महाकाव्यस्य विषयवस्तु अस्ति किन्तु किञ्चित् समीक्षणं मया क्रियते कथं न भारते पूर्वं महाकवि कालिदासः तत्पूर्वम् आदिकवि वाल्मीकिश्च अतिप्रसिद्धं महाकवि अस्तौ तयोः काव्येषु भावस्य प्राधान्यम् आसीत् भाषायां मार्मिकता सरसता प्रसादाश्च प्राप्यन्ते कालिदासस्य काव्ये स्वाभाविकी कृत्रिमता नासीत् भारती अलङ्कृतशैली तस्य काव्ये भावसौन्दर्य अपेक्षा पाण्डित्यप्रदर्शनं करोति अस्य महाकाव्यस्य कथा अद्भुतशैल्या कविना प्रतिपादिता किरातार्जुने महाकाव्यस्य अध्ययने ज्ञायते यत् आदौ समीक्षणं सर्वे जानन्ति एव किञ्चित् गवेषणकार्ये तस्य विषये महाकाव्यस्य विषये सम्यक् धारणा अवगतं धारणाम् अवश्यं प्रयोजनं किमुच्यते यदा व्याख्यानानि पठामः तर्हि यदि ग्रन्थस्य आदौ विस्तृततया ग्रन्थस्य मूलग्रन्थस्य विषये न जानीमः तर्हि तत्र शोधकार्ये बहवः समस्या आगच्छति तदर्थं समीक्षणं किञ्चित् किरातार्जुनं विषये कथयामि अस्य महाकाव्यस्य कथा महाभारते इतिहासस्य वनपर्व
उद्धृतम अस्ति दैतवनवासीनां जीवनभृत्यं संलक्ष्य लिखितम् इदं महाकाव्यं विशेषतः पांडवानां अन्नतमस्य प्रकाण्डवीरस्य मध्वपाण्डवस्य अर्जुनस्य किरातरूप वेषधारिण पशुपते शिवस्य सकाशात् अस्त्रोपलब्धिरूपं वृत्तम् उल्लिखति अस्य काव्यस्य नायक अर्जुनः काव्यस्य फलं दिव्यास्त्रलाभः एव अर्थात् अर्जुनस्य पाशुपत अस्त्र संपादनम् एव न हि कविना केवल महाभारतं कथाश्रित यथावत् आसीत् तथा न तु अनुवादकृतः तत्र तु स्वप्रतिभाया प्रतिभावशात् कल्पनाभि अपूर्वमिदं संपादितम् अत्र किरातार्जुन विषय किञ्चित् मया तु उक्तम् एतत्तु घटना बहु अष्टादश सर्ग पर्यन्तं वर्णनमस्ति परंतु आदौ तो किरातार्जुने व्याख्यानानां यदा संपादनं कुर्मः तर्हि विशेष अवगमनं जायते एतत् अस्ति किरातार्जुन महाकाव्यस्य कानि कति व्याख्यानानि वर्तन्ते संस्कृत वाङ्मये बहूनि महाकाव्यानि सन्ति तेषु कानिचन प्रकाशितानि कानिचन अप्रकाशितानि वर्तन्ते तेषु महाकाव्येषु अन्यतमं किरातार्जुन महाकाव्यम् अस्मिन् महाकाव्ये शब्द प्रयोग गांधीर्यं महाअर्थ परिपुष्टम नारिकेल पाक सम्मितम सुहृद चेत उद्गारित चेत न अभिनीतम काव्यमिदम एतादृशम अनुपम गौरवम भूष्ट काव्य अष्टादश सर्गः वर्तन्ते अष्टादश सर्ग मध्ये 1030 पद्यानि च विलसन्ति अपि सुविदितमेव एतत् काव्य प्रतितानां विदुषाम् अत्र हि काव्ये विहितानां गंभीर अर्थानां उपस्थापयितुं नाना देशजैः काव्य अभ्यासभिः परवर्ती काव्य जिज्ञासुभिः सुजन उपयोगात् रचिता सप्तत्रिंशत् व्याख्या वर्तन्ते तासु व्याख्यासु एतत् कालपर्यन्त मल्लिनाथ प्रणीतं घण्टापथ व्याख्यानं सम्पूर्णं विद्यते परन्तु अप्रकाशितानि अनेकानि व्याख्यानि संस्कृत वाङ्मये विद्यन्ते तेषु व्याख्यानेषु कानिचित् प्रकाशितानि कानिचित् अप्रकाशितानि अपि व्याख्या सन्ति तत्र व्याख्याकारः अस्माभिः यदा सम्पादनं कार्यं कुर्मः आदौ तु एन्सिसि न्यू केटलोगस् केटलोगस् ओराम् तत्र गत्वा यदा अ आ इ उ एतादृश अल्फाबेट् दृष्ट्वा यदि किरातार्जुन व्याख्यानं पश्यामः तर्हि व्याख्या कथम् आदौ तु विद्यामाधव टीकाकारः वर्तन्ते काशिकानाथ कृष्णकविः गङ्गासिंहः जोनराजः दामोदरमिश्रः देवराजभट्ट दुर्विनीतः धर्मराज विजयगणिः अल्लाद नरहरि नरहरि प्रकाशवर्ष हरिदास तेनुभट्ट काशीनाथ राजपिण्ड भागीरथीमिश्रः भरतसेनः बंकिमदासः विजयरामः नृसिंहः मनोहर शर्मणः माधवः लोकानन्द हरिदास अलाद एकनाथ कनकलालः सितिपति गंगाधर गंगासिंहः जीवनानन्दः वल्लभदेवः मंगलः मनोहर रविकीर्ति श्रीरंगदेवस्य एतानि व्याख्यानि अस्य काव्यस्य प्राशस्तं स्पष्टयति इत्युक्ते मया तु एनसीसी तः मम यदा शोधकार्यम् आसीत् तत्र अहं संगृहीकृतम् तत्र किं न किरातार्जुन व्याख्यान मध्ये आदौ तु एतत् व्याख्याकर्तारः वर्तन्ते तेषां कुत्र पाण्डुलिपिः वर्तन्ते तत् अन्वेषणं यदा कुर्मः तत् आदौ गन्तव्यम् एनसीसी मध्ये न्यू केटलोगस् केटलोगस् ओरा तत्र गत्वा तेषां कुत्र कुत्र यदा मया तु विद्यामाधव उपरि कार्यं कृतं विद्यामाधवे आदौ तु कुत्र प्रकाशितं वा अप्रकाशितं तस्य कथम् अन्वेषणं कुर्मः यदि एतद् व्याख्यानं मम व्याख्याकर्तारः नामानि उच्यन्ते तर्हि कथं व्याख्या प्रकाशितमस्ति वा अप्रकाशितं कथं गवेषणं कुर्मः ते विषये आदौ तु एनसीसी मध्ये पश्यामः तथा एनसीसी दृष्ट्वा अस्माभिः यदि सम्यक्तया पठामः तर्हि इत्यादि ये सौध पुस्तकानि वर्तन्ते
संस्थान मध्ये डिस्क्रिप्टिव एकम डिस्क्रिप्टिव कैटलॉग इति उच्यते एकम तत्र मध्ये कुत्र कुत्र प्रकाशितम् अस्ति अधुना तु तत् प्रकाशित न भवति परन्तु आदौ तु प्रकाशितम् अस्ति संस्थान पक्षतः परन्तु आदौ तु एनसीसी पश्यामः तदनन्तरं डिस्क्रिप्टिव कैटलॉग विभिन्न यदा मातृका संपादने प्रधानतया मया यथा यदा शोध कार्यं कृतं मया तु जीएमएल अतः मद्रपुर मध्ये मद्रास यूनिवर्सिटी मध्ये जीएमएल गवर्नमेंट ओरिएंटल रिसर्च इंस्टीट्यूट तत्र पंच महाकाव्यानां विशेषतया दक्षिण भारते मातृका संपूर्णतया मिलति तत्र त्रयाणां संग्रहालयानां नामानि कथयामि जीएमएल गवर्नमेंट ओरिएंटल रिसर्च इंस्टीट्यूट मैसूर ओरिएंटल रिसर्च इंस्टीट्यूट त्रिवेंद्रम ओरिएंटल रिसर्च इंस्टीट्यूट एते त्रयाणां मध्ये पंच लक्षाणि पाण्डुलिपि वर्तन्ते पाण्डुलिपयः वर्तन्ते यदि पश्यामः तर्हि आभारते दक्षिण भारते संपूर्णतया एते सर्वत्र मातृकानां तत्रैव उपलभ्यते मया तु आदौ प्रथमकार्यं मद्रपुर मध्ये जीएमएल तः प्रथम आनीतं विद्यामाधव व्याख्या तद्व्याख्या अस्य व्याख्यान सम्पादनकार्ये प्रधानं तु कष्टमायाति लिपिपरिचयः आदौ तु ग्रन्थलिपि मध्ये आसीत् ग्रन्थलिपि लिपिज्ञानं तु विशेषतः मातृका सम्पादने लिपिज्ञानम् आवश्यकता वर्तते लिपिज्ञानं तु यदि मासपञ्चकं प्रयासः कुर्मः तर्हि लिपिज्ञानम् आयाति लिपिज्ञानेन तत्र अस्य व्याख्याः मया यत् कार्यं कृतं विद्यमाधवीय व्याख्यानम् अस्य व्याख्याया द्वाविंशति सङ्खका मातृका प्रतिलिपय आसीत् नाना मातृका ग्रन्थालयेषु सन्ति एव अस्य व्याख्याया मातृका मलयालम् लिपि नन्दिनागरी देवनागरी लिपिषु उपलभ्यन्ते मया तु आदौ विद्यामाधव तु दक्षिणभारते कर्णाटक प्रदेश विद्वांस आसीत् तदर्थं तत्रत्य नन्दिनागरी लिप्या उपलभ्यन्ते तत् आदौ मया आनीतम् अत्र आलोचयामः किरातदिने एतत् त्रयत्रिंशत् व्याख्यानं प्रकाशितं प्रपद तत्र प्रकाशितमस्ति जोनराज प्रकाशवर्षस्य टीका प्रकाशितमस्ति द्वयमध्ये राष्ट्रीयसंस्कृत विद्यापीठं तिरुपतौ जड्डिपाल महोदय तु रिसर्च यूजीसी मध्ये प्रोजेक्ट् नीत्वा जोनराज प्रकाशवर्षम् एतद् द्वयं प्रकाशितं कृतं प्रकाशनं कृतं जड्डिपाल महोदय अनन्तरं मया तु विद्यामाधव प्रथमतः नवमसर्गपर्यन्तं मया प्रकाशितं पिएच्डि रूपेण तदनन्तरं दशमतः अष्टादशसर्गपर्यन्तं इतोपि कार्यं कर्णाटककेन्द्रियविश्वविद्यालये जातम् अन्यश्च वल्लवदेव टीका एतत्तु राष्ट्रीयसंस्कृतविद्यापीठे मध्ये प्रकाशितमस्ति पिएच्डि रूपेण प्रदीपटीका धर्मराज विजयगणिनी तत्तु गुजरात् प्रान्ते वीरशासनमिति संस्थायाः प्रकाशितमस्ति मया तु एतत् 2020 मध्ये कलेक्शन् कृतम् एतत्तु 21, 22, 23 मध्ये प्रकाशितम् अस्ति वा नास्ति मया न ज्ञायते परन्तु दीर्घतर कथयामि इतोपि काशिकानाथ कृष्णकवि गङ्गासिंह दामोदर मिश्र देवराजः दुर्विणीतः काशीनाथ राजपिण्डः भागीरथी मिश्र बङ्किमदास विजयराम नृसिंहः मनहर शर्मण माधव लोकानन्द हरिदास अल्लाद एकनाथ कनक एतेनां व्याख्यानां न प्रकाशितानि भवन्ति परन्तु आदौ तु काठिन्यमायाति लिपिज्ञानम् एतत्तु हरिदास अल्लाद एकनाथ तु अस्माकं बङ्गदेशे एशियाटी सोसैटी मध्ये मातृका उपलभ्यन्ते ते तु मीडियम् बेङ्गाली लिपि मध्ये वर्तन्ते तत् बङ्गलिपि यादृशी वर्तन्ते किञ्चित् स्टैलिश् कृत्वा स्केच् माध्यमेन कृतमस्ति तत्तु मीडियम् बेङ्गाली ये जानन्ति तत् तत्र लोकानन्दः हरिदास अल्लाद एकनाथस्य प्रकाशनं कर्तुं शक्यते अधुनापि पिएच्डि टापिक् नीत्वा कार्यं कर्तुं शक्यते इतोपि मम प्रकाशनविषये किरातार्जुनीयं शिशुपालवधं नैषधचरितम् इतोपि
बहवः मातृका ग्रन्थः वर्तन्ते तेषां व्याख्यानोपरि यदि प्रकाशनं कुर्मः तर्हि ये ग्रन्थः लिखितवन्तः तेषाम् आत्मा बहिःप्रकाशनं जायते। तेषां यदि तत्र पण्डितानाम् आत्मा तु ग्रन्थमध्ये विद्यन्ते, तेषां यदि मातृकानां समेषां यदि बहिरानयार्थं कुर्मः तर्हि तेषाम् आत्मानं बहिःप्रकाशं कर्तुं शक्यते। इतोपि किरातार्जुन व्याख्यान मध्ये इतोपि मया तु फिजिकल एडिशन न कृतम्, एतत् कोऽपि मम मित्राणि सन्ति ते उक्तवन्तः ये भवन्तो विद्यमाधव प्रकाशितम् अस्ति तर्हि मया तु विद्यमाधव कार्यं कर्तुं शक्यते, इतोपि कार्यं कर्तुं शक्यते फिजिकल एडिशन। मया तु ये तिस्रमातृका ग्रन्थाः कृताः, परन्तु कोऽपि पञ्च षष्ठ दशम मित्वापि कार्यं कर्तुं शक्यते, तत्तु पाठदोषः अधिकाधिकं दर्शयितुं शक्यते। यदा पुना इन्स्टिट्यूट् रिसर्च् इन्स्टिट्यूट् मध्ये महाभारत विंशति मातृका नीत्वा बहवः विद्वांसकार्यं कृतवन्तः, अधुनापि चलति। एतादृश सौन्दर्यकार्यं मेनस्क्रिप्ट् अथ मातृका ग्रन्थे कर्तुं शक्यते। अस्माभिः यत् प्रकाशितमस्ति तदुपरि कार्यं न कर्तते। अधुना नूतन क्रिटिकल् एडिशन् बहवः ग्रन्थाः यत् प्रकाशितमस्ति तदपि नीत्वा यदि मातृकत्रयं स्वीकृतम् अहं पञ्च वा षड् वा अष्ट वा दश वा नीत्वा यदि कुर्मः तर्हि शोधकार्यं कर्तुं शक्यते। इतोपि मातृकाग्रन्थस्य कुत्र प्रकाशनमस्ति तेषां विषये यदि अधुना शौचगङ्गा मध्ये पश्यामः तर्हि सम्यक्तया सर्वेषां विश्वविद्यालयानां मातृका ग्रन्थ वा पीएचडि रिसर्च् थीसिस् वर्तते तत्र दृष्ट्वापि कुत्र किं कार्यं, यदि किरातार्जुने पश्यामः, मया तु किरातार्जुनं विषये कथयामः, अहं यदा मद्रपुरी विश्वविद्यालये मेनस्क्रिप्ट् डिपार्ट्मेण्ट् एन्सिसि केटलाग् मध्ये कार्यं कुर्मः तस्मिन् मध्ये मया नैषधचरिते इतोपि परिचयानाम् अप्रकाशितानां टीका दृष्टवन्तः, तदा किन्तु न आनीतं, मया तु एकम् आनीतं। तदनन्तरम् अस्माकं राष्ट्रियसंस्कृत विद्यापीठे तिरुपतौ एकं प्रकाशितमस्ति तत्। अधुना बहवः वर्तन्ते एसएटी कोलकाता मध्ये, एसएटी सोसैटी, अस्माकं संस्कृत कालेज् कोलकाता युनिवर्सिटि मध्ये, ये तु न ददा, ते तु बहु कष्टेन तेषां प्रकाशनं भवति, परन्तु दक्षिणभारते सहजतया सुलभतया दीयन्ते। एकं नेतार नीत्वा यदि गच्छामः तर्हि सम्यक्तया सर्वं मनस्कृ नीत्वा गच्छतु, प्रकाशनं यदा भवति एकं पुस्तकं प्रेषयतु, ते तु एवं कृत्वा मनस्कृत् धनमपि न स्वीकुर्वन्ति, केवलं शीलीकरणार्थं द्विसहस्रं वा चतुस्सहस्रं नीत्वा सहसा एवं ते प्रेषयन्ति। यदि दूरवाणी मध्ये प्रेषयामः वा किमपि यदि मेल् मध्ये कृत्वा प्रेषयामः ते प्रेषयन्ति सुलभतया। इति उक्ता मम साक्षात् गुरव निर्देश सरणी महोदय, तेषां कृते हार्दिकं धन्यवाद महोदय। मम अवसर दत्तव्य एवं च अस्मिन् गणमाध्यमे उपस्थितेभ्य सर्वेभ्य मम प्रणमञ्जलि निवेदनं कृत्वा मम भाषणं समापयामि। जयतु संस्कृत, जयतु भारत। धन्यवादाः देवव्रत बेरा महोदयः। भवन्तः आलोचनाभ्यन्तरे मातृका शास्त्रं किं, तत्र मातृका शास्त्रं भवति मेनुस्क्रिप्ट् नाम पाण्डुलिपिः, पुनश्च मातृका शास्त्रं तत्र मातृका शास्त्रं सम्पादनार्थं कथं लिपिज्ञानस्य आवश्यकता वर्तते, तत्र मातृका शास्त्रं लिपिज्ञानम् इति अनयोर्मध्ये कः सम्बन्धः, अस्मिन् विषये भवन्तः आलोचितवन्तः। दक्षिणप्रदेशे तत्र ग्रन्थलिपि प्रचलति, काश्मीरप्रदेशे शारदालिपि प्रचलति, तर्हि कथं पाण्डुलिपि सम्पादनार्थम् आदौ लिपिज्ञानस्य आवश्यकता वर्तते अस्मिन् विषये मातृका सम्पादनं कथं कुर्यात्, तदर्थं किं किं वा तदर्थं कानि उपादानकारणानि सन्ति
अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः, यथा लिपि विषयकं ज्ञानम् आवश्यकं, व्याकरण विषयकं ज्ञानम् आवश्यकं, पाण्डित्यम् आवश्यकं, वैशारद्यम् आवश्यकं, तत्र यद् लिखितम् अस्ति तद् तत् कियत् सत्यं, कियत् प्रमाणयुक्तम्, एवं प्रकारेण तत्र सम्पादयितुः ज्ञानम् अपेक्षते। ग्रन्थसम्पादनप्रक्रिया प्राचीनभारते तत्र भवति, विशेषतः ग्रन्थसम्पादनप्रक्रिया प्राचीनभारते, पुनश्च तत्र क्रिटिकल् एडिशन् श्रुतिपरम्परया, अथवा ग्रन्थसम्पादनसमये तत्र किं भवति न प्रमादो जायते, भवन्तः उक्तवन्तः, तत्र लेखकस्य भ्रमवशात् वा स्वल्पज्ञानवशात् वा लिखितजनितत्रुटिवशात् तत्र भ्रमः जायते। पुनश्च पाठान्तराणि यानि प्राप्यन्ते तत्र किं किं कारणानि भवितुमर्हन्ति, तत्र परम्परा प्राप्तानां ग्रन्थानां तत्र कारणं भवति, लेखकप्रमादः भवति, एवं प्रकारेण बहूनि तत्र कारणानि भवितुमर्हन्ति। अस्मिन् विषये भवन्तः सम्यक् रूपेण आलोचितवन्तः। पुनश्च तत्र पाण्डुलिपिसम्पादने कानि लेखनद्रव्याणि तत्र आवश्यकानि सन्ति, अस्मिन् विषये अपि भवन्तः सम्यक् रूपेण आलोचितवन्तः। तत्र कथं त्रुटिः जायते वा पाठान्तरं कथं भवति, अस्मिन् विषये अपि भवन्तः सम्यक् आलोचितवन्तः। पुनश्च मूलग्रन्थसम्पादनं तत्र हस्तलिखितपाण्डुलिपिं, मूलग्रन्थसम्पादनार्थं तत्र हस्तलिखितपाण्डुलिपेः आवश्यकता वर्तते, अस्मिन् विषये भवन्तः आलोचितवन्तः। पुनश्च प्राच्यपाश्चात्ययोः पाठविषये यदि क्रिटिकल् एडिशन् कर्तुं कोऽपि इच्छति तर्हि तत्र प्राच्यपाश्चात्ययोः पाठविषये तस्य ध्यानम् अवश्यमेव दातव्यं। तत्र पाठदोषानां तत्र कारणं किम् अस्ति, तत्र लिपिकारस्य प्रमादः, अज्ञानता, अस्मिन् विषये भवन्तः तत्र पाण्डुलिपिसम्पादनसमये किं किं करणीयं, किं किम् अवधारणीयं, किं किं चिन्तनीयम्, अस्मिन् विषये भवन्तः सम्यक् रूपेण आलोचितवन्तः। पुनश्च किरातार्जुनीयस्य किरातार्जुनीयमहाकाव्यस्य तत्र याः पाण्डुलिपयः उपलभ्यन्ते ताः पाण्डुलिपयः कुत्र कुत्र प्राप्यन्ते, यथा भवन्तः तत्र मैसूर् लैब्ररी, गोमेल् इत्यादि भवन्तः सम्यक् रूपेण उक्तवन्तः। अस्मिन् विषये मन्ये अस्माकं ये शोधच्छात्राः ये शोधं कुर्वन्ति इदानीं पाण्डुलिपिम् आधारीकृत्य तेषां महान् उपकारः भविष्यति, कुत्र गत्वा ते पाण्डुलिपिसङ्ग्रहं करिष्यन्ति, अस्मिन् विषये भवद्भिः प्रदत्ता सूचना तेषां कृते महान् उपकाराय भविष्यति। पुनश्च भवतां यत् कार्यं वर्तते तत् तस्मिन् विषये भवन्तः सम्यक् रूपेण आलोचितवन्तः। इति हेतोः व्यासश्रीपरिवारपक्षतः भवतां साधुवादं कृतज्ञतां विनिवेदयामि। अस्माभिः सह ये तावत् भारतवर्षस्य कोणानुकोणतः जनाः, विद्वांसः, शोधच्छात्राः संयोजिताः सन्ति, ते बहु समयं व्यीकृत्य अत्र अस्माभिः सह संयोजिताः सन्तः श्रुतवन्तः, तेभ्यो अपि व्यासश्रीपरिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अत्र डाक्टर् ज्योति बरुवा आसामप्रदेशतः संयुक्ताः सन्ति, गुजरातप्रदेशतः प्रीतिपुजारा महोदयः, गतिकृष्णपाणिग्राहीमहोदयः सन्ति, केरलतः नारायणन् नम्बूदरी महोदयः सन्ति, ओङ्कारनाथ पाठकमहोदयः सन्ति, रायगंज विश्वविद्यालयतः अतनु आढ्य महोदयः सन्ति। एतदतिरिक्तं मम बहवः शोधच्छात्राः अत्र संयोजिताः सन्ति, यथा सुब्रत सरकार महोदयः अत्र अस्ति, मानसी माल् वर्तते, बादल देवशर्मा वर्तते, विश्वनाथ महतो वर्तते, एतेषां समेषां व्यासश्रीपरिवारपक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। यतोहि येषां कृते अयं कार्यक्रमः प्रचलति ते यदि संयोजिताः न भविष्यन्ति तर्हि अस्माकं कार्यक्रमस्य सफलता कथं न भविष्यति। इति हेतोः अत्र उपस्थितेभ्यः सर्वेभ्यः व्यासश्रीपरिवारपक्षतः साधुवादं कृतज्ञतां विनिवेद्य आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति अस्मिन् विषये सूचनां दातुम् अहम् अनुरुन्धे अस्माकं समन्वयकमहोदयान् आचार्यान् बुद्धेश्वर षडङ्गी महोदयान्। आचार्यः
ते तु संयोजिताः सन्ति मन्ये श्रुतुं न पाठयन्ति तर्हि अस्तु आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति परवर्ती समये वयं सूचनां दास्यामः इदानीं शान्तिपाठार्थम् अहम् अनुरुन्धे अस्माकम् अस्य कार्यक्रमस्य निदेशकान् तत्र उमाकान्तपण्डा महोदया पण्डावर्याः अनुरुध्यन्ते भवन्तः कृपया शान्तिपाठं कुर्वन्तु पण्डा महोदय हरिः ओम् श्रीगुरुभ्यो नमः ओम् पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते स्वस्ति प्रजाभ्यो परिपालयन्तम् न्यायेण मार्गे न महीमहीसा गोब्राह्मणेभ्यो शुभमस्तु नित्यम् लोका समस्ता सुखिनो भवन्तु ओम देहो शांति अंतरिक्षम शांति पृथ्वी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्मा शांति सर्वं शांति शांतिरेव शांति समा शांतिरेधि ओम शांति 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 ओम सर्वेभ्यो नमो नमः अस्तु धन्यवादाः पण्डा महोदयाः प्रशांत महोदयः धन्यवादं जहरामः इदानीं विश्वकल्याणार्थं वयं तावत् शान्तिमन्त्रम् उपस्थापयामः सर्वे अन्म्यूट् कुर्वन्तु आगामिनि भानुवासरे पुनश्च पश्यामः एतत् मधुना विषयम् उदरित्युक्ते व्याख्यानं भविष्यति सर्वे भवन्तु सुखिनः सर्वे निरामयः सर्वे भद्राणि सर्वेभ्य नमो नमः जयतु भारतम् जयतु संस्कृतम् जयतु जागायनम् जयतु अनुसन्धानम् सर्वेभ्य नमो नमः